कश्यप्यात्रि भरद्वाजो विश्वामित्रोऽथ गौतम जमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्वद्यं नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतम जमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्वद्य नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतम जमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्वद्यं नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतम जमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्वद्य नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतम जमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्वद्यं नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतम जमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्वद्य नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतम जमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्वद्यं नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतम जमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्वद्य नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतम जमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्वद्यं नमो नमः कश्यप्यात्रिर्भरद्वाजो
विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिभरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिभरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिभरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिभरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिभरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिभरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिभरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिभरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिभरद्वाजो विश्वामित्रोऽथ गौतमः
जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्यं नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्यं नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्यं नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्यं नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्यं नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च
सप्ते ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः कश्यप्यात्रि भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः दहन्तु पापं सर्वं गृह्णन्वाद्याय नमो नमः कश्यप्यात्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ते ऋषयः स्मृता दहन्तु
दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्यं नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्यं नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्यं नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्यं नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं गृह्णन्त्वद्य नमो नमः दहन्तु पापं सर्वं गृह्णन्त्वद्यं नमो नमः कश्यप्यत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्वं
गृहान्वाद्याय नमो नमः दहन्तु पापं सर्व गृहान्वाद्याय नमो नमः कश्यप्यात्रिभरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्व गृहान्वाद्याय नमो नमः दहन्तु पापं सर्व गृहान्वाद्याय नमो नमः कश्यप्यात्रिभरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्ते ऋषयः स्मृता दहन्तु पापं सर्व गृहान्वाद्याय नमो नमः दहन्तु पापं सर्व गृहान्वाद्याय नमो